दक्षिणामूर्त्यष्टकम् थर्ड and fourth श्लोका। यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते। यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते। सदात्मकमसत् कल्पार्थकं भासते। यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते। यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते। साक्षात् तत्त्वमसीति साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्। साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्। यत् साक्षात् करणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। यत् साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। यत् साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्री गुरुमूर्तये नम इदम् श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। Let us practice. यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते। साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्। यत् साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। Once again. यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते। साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्। यत् साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ।
भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नेक्स्ट नानाच्छिद्र घटोदरस्थितमहा दीपप्रभाभास्वरम् नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत् भान्तमनुभात्येतत् समस्तं जगत् भान्तमनुभात्येतत् समस्तं जगत् जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये Let us practice. नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत्
तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये Let us practice once third and fourth shloka. यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात् करणात् भवेन्न पुनरावृत्तिर्भवाम्हो निधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नानाचिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये